नमस्ते भगिनी। नमस्ते भगिनी। ओम श्री गुरुभ्यो नमः। ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागत्स्यं प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिः सम्भृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति। शप्तार्थैनं प्रत्यगासोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम्। दुग्धाम्भोधेर्मध्यभाजित्रिकूटे क्रीडञ्चैले यूथपोयवशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः। स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदा न प्रजानन् कदाचित्। शैलप्रान्ते धर्मतातः सरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे। हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वकानां त्वत्सेवाया वैभवाद् दुर्निरोधं युध्यन्तौ वत्सराणां सहस्रम्। प्राप्ते काले त्वत्पदैकाग्र्य सिद्धै नक्राक्रान्तं हस्तिवर्यव्यधास्त्वम् प्राक्तनज्ञानभक्तिः शुण्ढोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन् निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोन्वगादिपरात्मन् श्रुत्वा स्तोत्रं समस्तं ब्रह्मेशार्दै नाहमित्यप्रयाते। सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूपुरस्तात् हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे स अस्ति त्वत्सारूप्यं प्राप्यते दीप्यते स्म। एतद्वृत्तं त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं धिष्ण्यौ विष्णो पाहि वातालयेश। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। Uttam Bhagini, 3 places I just want you to repeat. Third sloka, fourth pada.
त्वद्भक्तानां कुत्र नोत्कर्षलाभः. Fourth pada, third. Fourth pada, 4.3. 4.3. शैलप्रान्ते धर्मतान्तः सरस्या. Garma, Bhagini. Garma, right? धर्म. Dharma va? धर्म. Garma or dharma? Da is there in my book. It is dharma da. Dharma va? Oh, okay. My book it is dharma. Dharma, that is the correct one, huh? Syam. Okay. Okay, I will correct my book. It said Okay. dharma there. Okay. I will get it. Okay. And 7 first line. 7 first line. आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्ढोत्क्षिप्तैः पुण्डरीकैः समर्चन्. 8th 2. ब्रह्मेशार्दैः मिथ्यप्रयाते. Okay, very good. धन्यवादः. नमस्ते भगिनी. नमस्ते भगिनी. अथ 26तमं दशकं गजेन्द्रमोक्षवर्णनम्. इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायं मग्नधीरादुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्. कुम्भोद्भूतिः सम्भृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं तत्स्वव्यक्तिधन्यम्. दुग्धाम्भोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूथपो यौवशाभिः सर्वं जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः. स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्थं त्वत्प्रणुन्नोभिरेमे. हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वकानाम्. तत्त्वत्सेवाय वैभवाद्दुर्निरोधम् युध्यन्तं तौ वत्सराणां सहस्रम्. प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राकान्तं हस्तिवर्यौ व्यथास्त्वम्. आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोऽन्वगादीत्परात्मन्. श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात्. हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे स हस्ती
त्वत्सारूप्यं प्राप्यते दीप्यते स्म एतद्वृत्त्वं त्वां च मां च प्रज्ञेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्ण्यौ विष्णो पाहि वातालयेश नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Uttam Bhagini, Uttam. Couple of places. Second, fourth, 2.4. हस्तीन्द्रत्वं तत्स्वति Tat kada. Tvat Bhagini. Tvat. हस्तीन्द्रत्वं Tat smriti vyakti dhanyam. व्यक्तिधन्यम् One more time. हस्तीन्द्रत्वं सा मा भगिनी Ta it va it is. it is okay हस्तीन्द्रत्वं Tvat smriti vyakti dhanyam. तत् स्मृति ओके भगिनी Tat smriti. And third 2 and 3. क्रीडन् शैले यूथपो यौवशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या Sarvan. And last time by flow we made some mistakes, but now it's correct. 5.4. शान्त्यर्थं हि शान्तिदोषि Shranti. yes, Not the Shanti. Okay. Shranti. शान्त्यर्थं हि शान्तिदोषि स्वकानाम् Very good. 6.1. आर्तिव्यक्त No, 6.1, Bhagini, sorry. 6.1. Yeah. त्वत्सेवाय वैभवाद्दुर्निरोधम् Tvatsevaya Vaibhava. And the Tvat, like, yeah, in flow you are making something different sound. On the 7.1. 7 आर्तिव्यक्तप्राक्तनज्ञानभक्तिः Very good. I didn't hear that Dvitam before. Dhanyawad, Bhagini. धन्यवादः Namaste, Bhagini. Namaste, Bhagini. षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम् इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजग त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमादित्यकामम् कुम्भोद्भूतिः सम्भृतक्रोधभारः तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वात्तैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यं दुग्धाम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् चैलेयूतपोयवशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयङ्केदा न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां युक्तैः सार्धं त्वत्प्रणुन्नोभिरेमे कुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः
जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषिस् स्वगानां त्वत्सेवाया वैभवाद्दुर्निरोधं युध्यन्तं तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैगाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यौ व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डो शिब्धैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादित्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाकमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् दाक्ष्यारूढप्रेक्षितो भूः पुरस्तात् हस्तीन्द्रं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य दीप्यते स्म एतद्वृत्तं त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनन्तेन सार्धं गतस्त्वं तिष्ण्यौ विष्णो पाहि वातालयेश नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते. Very good, Uttam Bhagini. Only I couldn't hear your Mahaprana for some places, but I think probably that is came with the flow. That's all right. Seventh Padam, seventh sloka, second, 7.2. शुण्डो क्षिप्तैः पुण्डरीकैः समर्चन्. Okay, Shundot, Shiptai, flow like was I heard it different. But other than that, you stressed on Mahaprana for some places I couldn't hear it properly, but otherwise the wordings are correct. धन्यवाद भगिनी. Namaste Bhagini. नमस्ते भगिनी. अथ षट्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्. One more time, the topic? अथ षट्विंशतितमं दशकं Vimshatitam. Shankarasha. षट्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्. इन्द्रत्युम्न पाण्ड्यकण्ठादिराजः त्वद्भक्तात्मा सन्तनात्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवाकस्त्यं प्राप्तमादित्यकामम्. कुम्भोद्भूतिः सम्पृतक्रोधभारः सप्तात्मा त्वम् अस्ति भूयं भजेति. One more time, the same line. कुम्भोद्भूतिः सम्पृतक्रोधभारः सप्तात्मा त्वम् अस्ति भूयं भजेति. शप्त्वा तैनं प्रत्यगात् सोऽभिलोपे अस्तीन्द्रत्वं त्वत् स्मृतिः व्यक्तिधन्यम्. Third pada. शप्त्वा तैनं प्रत्यगात् सोऽभिलेपे. Okay. Then next, third one. Third. दुक्ताम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूतपोयौ वशाभिः सर्वान् जन्दूनत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः. Then स्वेन स्तेम्ना दिव्यदेशात्वशक्त्या One more time. Repeat the same line. स्वेन स्तेम्ना दिव्यदेशत्वशक्त्या
सोऽयं केधान प्रजानन् कथाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूतैः सार्तन् त्वं प्रणुन्नोभिरेमे देन् ऊहुस्तावत् देवलस्याभिशापात् ग्राहीभूतस्तश्चले वर्तमानः जग्राहैनम् अस्तिनं पाददेशे शान्त्यर्थम् विश्रान्तितोऽसि स्वखानाम् त्वत्सेवाया वैभवा दुर्निरोधम् युध्यन्तं तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैगाग्र्यसिद्ध्यै नग्राक्रान्तम् अस्तिवर्यौ व्यतास्त्वम् आर्त्युव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोषिप्तैः पुण्डरीकैः समर्चन् पूर्वाप्यस्तन्निर्विशेषात्मनिष्ठं सोस्त्रं श्रेष्ठं सोन्वगादीत् परात्मन् Like one more time, the last pada. श्रोत्रं श्रेष्ठं सोन्वकादीत् परात्मन् Imma makara irukka bagini? There is a makara. போட சொன்னாமா சொல்லி கொடுக்கும்போது டீச்சர் சொன்னா போடுறதுக்கு Usually stotra shreshtha. அதுதான் இந்த இடத்துல மாத்திரம் வரும் ஸ்பெசிபிக்கா மாலதி பக்னி சொன்னா. Very good, very good. Then that's good. ஏன்னா அது ராவோட முடிஞ்சிரும் புக்ல, அதுக்காக நீங்க மகாரா சேர்த்துக்கோங்கன்னு சொன்னா. Okay. ஸ்ருத்வா சூத்ரன் நிர்குணஸ்தம் சமஸ்தம் பிரம்மே சாத்யை நாகமித்ய பிரயாதே सर्वात्मा त्वं भूरि कारुण्य वेगात् दाक्ष्यारूढ प्रोक्षितो भू पुरस्तात्. One more time. The last time. दाक्ष्यारूढ प्रोक्षितो भू. Pro kadiyadu. Pray. Pray bagni. No ro. द्राक्षारूढ प्रेक्षिता भू पुरस्तात्. प्रेक्षितो भू पुरस्तात्. Okay. अस्तीन्द्रन्तम् अस्तपद्मेन धृत्वा शक्रेण त्वं नक्रवर्यौ व्यधारीः गन्धर्वेऽस्मिन् मुक्तशापे स अस्ति तत्सारूभ्यं प्राप्य दीप्यते स्म एतत् वृन्दन् त्वां च मां च प्रेगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् युत्युक्त्वैनं तेन सार्धं कदस्त्वं दिश्यन्यौ विष्णो पाहि वातालयेश. First line one more time. एतत् वृन्दन् त्वां च मां च प्रेगेयः. प्रगेयः. Okay. नारायणाखिल गुरो भगवन् नमस्ते. नारायणाखिल गुरो भगवन् नमस्ते. Very good, Bhagini. I think I didn't mark down, but it is better than last time. Yeah, because as you said, I am reading with this thing. Pencil. Still like some mistakes coming, but it is better than before. So use the pencil. Try to say the each word completely. Next time. Try to say like Danyam, Da, In, Ya, Im. All 4 letters we need to hear it. Yeah. So you try to next time each letter you try to when you go with your pencil, make sure you utter each letter as clear as you can. Okay. Okay. Dhanyawad. Far better. Dhanyawad. Dhanyawad.